शब्दरूपाणि अजन्ताः अच् स्वराः स्वरवर्णाः अन्ते येषान् ते अजन्ताः। पुल्लिङ्गशब्दाः अकारान्ताः पुल्लिङ्गशब्दाः। अकारान्तः देव। अत्र अन्तिमवर्णः अ, अतः अकारान्तः इति। अकारान्तः पुल्लिङ्गः देव शब्दः। देवः देवौ देवाः प्रथमा। देवं देवौ देवान् द्वितीया। देवेन देवाभ्यां देवैः तृतीया। देवाय देवाभ्यां देवेभ्यः चतुर्थी। देवात् देवाभ्यां देवेभ्यः पंचमी। देवस्य देवयोः देवानां षष्ठी। देवे देवयोः देवेषु सप्तमी। हे देव हे देवौ हे देवाः संबोधनम्। अकारान्तः पुल्लिङ्गः राम शब्दः। रामः रामौ रामाः प्रथमा। रामं रामौ रामान् द्वितीया। रामेण रामाभ्यां रामैः तृतीया। रामाय रामाभ्यां रामेभ्यः चतुर्थी। रामात् रामाभ्यां रामेभ्यः पंचमी। रामस्य रामयोः रामाणां षष्ठी। रामे रामयोः रामेषु सप्तमी। हे राम हे रामौ हे रामाः संबोधनम्। इकारान्ताः पुल्लिङ्गशब्दाः। इकारान्तः कवि। अत्र अन्तिमवर्णः इ, अतः इकारान्तः इति। इकारान्तः पुल्लिङ्गः कवि शब्दः। कविः कवी कवयः प्रथमा। कविं कवी कवीन् द्वितीया। कविना कविभ्यां कविभिः तृतीया। कवये कविभ्यां कविभ्यः चतुर्थी। कवेः कविभ्यां कविभ्यः पंचमी। कवेः कव्योः कवीनां षष्ठी। कवौ कव्योः कविषु सप्तमी। हे कवे हे कवि हे कवयः संबोधनम्। इकारान्तः पुल्लिङ्गः हरि शब्दः। हरिः हरि हरयः प्रथमा। हरिं हरि हरीन् द्वितीया। हरिणा हरिभ्यां हरिभिः तृतीया। हरये हरिभ्यां हरिभ्यः चतुर्थी। हरेः हरिभ्यां हरिभ्यः पंचमी। हरेः हर्योः हरीणां षष्ठी। हरौ हर्योः हरिषु सप्तमी। हे हरे हे हरि हे हरयः संबोधनम्। उकारान्ताः पुल्लिङ्गशब्दाः। उकारान्तः शम्भु। अत्र अन्तिमवर्णः उ, अतः उकारान्तः इति। उकारान्तः पुल्लिङ्गः शम्भु शब्दः। शम्भुः शम्भु शम्भवः प्रथमा। शम्भुं शम्भु शम्भून् द्वितीया। शम्भुना शम्भुभ्यां शम्भुभिः तृतीया। शम्भवे शम्भुभ्यां शम्भुभ्यः चतुर्थी। शम्भोः शम्भुभ्यां शम्भुभ्यः पंचमी। शम्भोः शम्भोः शम्भूनां षष्ठी। शम्भौ शम्भोः शम्भुषु सप्तमी। हे शम्भो हे शम्भु हे शम्भवः संबोधनम्। उकारान्तः पुल्लिङ्गः गुरु शब्दः। गुरुः गुरु गुरवः प्रथमा। गुरुं गुरु गुरून् द्वितीया। गुरुणा गुरुभ्यां गुरुभिः तृतीया। गुरवे गुरुभ्यां गुरुभ्यः चतुर्थी। गुरोः गुरुभ्यां गुरुभ्यः पंचमी। गुरोः गुर्वोः गुरूणां षष्ठी। गुरौ गुर्वोः गुरुषु सप्तमी। हे गुरो हे गुरु
हे गुरवः संबोधनम्। ऋकारान्ताः पुल्लिङ्गशब्दाः। ऋकारान्तः पितृ। अत्र अन्तिमवर्णः ऋ, अतः ऋकारान्तः इति। पिता पितरौ पितरः प्रथमा, पितरं पितरौ पितॄन् द्वितीया, पित्रा पितृभ्यां पितृभिः तृतीया, पित्रे पितृभ्यां पितृभ्यः चतुर्थी, पितुः पितृभ्यां पितृभ्यः पञ्चमी, पितुः पित्रोः पितॄणां षष्ठी, पितरि पित्रोः पितृषु सप्तमी। हे पिता हे पितरौ हे पितरः संबोधनम्। ऋकारान्तः पुल्लिङ्गः नेतृ शब्दः। नेता नेतारौ नेतारः प्रथमा, नेतारं नेतारौ नेतॄन् द्वितीया, नेत्रा नेतृभ्यां नेतृभिः तृतीया, नेत्रे नेतृभ्यां नेतृभ्यः चतुर्थी, नेतुः नेतृभ्यां नेतृभ्यः पञ्चमी, नेतुः नेत्रोः नेतॄणां षष्ठी, नेतरि नेत्रोः नेतृषु सप्तमी। हे नेत हे नेतारौ हे नेतारः संबोधनम्। स्त्रीलिङ्गशब्दाः। आकारान्ताः स्त्रीलिङ्गशब्दाः। आकारान्तः माला। अत्र अन्तिमवर्णः आ, अतः आकारान्तः इति। आकारान्तः स्त्रीलिङ्गः माला शब्दः। माला माले मालाः प्रथमा, मालां माले मालाः द्वितीया, मालया मालाभ्यां मालाभिः तृतीया, मालायै मालाभ्यां मालाभ्यः चतुर्थी, मालायाः मालाभ्यां मालाभ्यः पञ्चमी, मालायाः मालयोः मालानां षष्ठी, मालायां मालयोः मालासु सप्तमी। हे माले हे मालाः संबोधनम्। आकारान्तः स्त्रीलिङ्गः रमा शब्दः। रमा रमे रमाः प्रथमा, रमां रमे रमाः द्वितीया, रमया रमाभ्यां रमाभिः तृतीया, रमायै रमाभ्यां रमाभ्यः चतुर्थी, रमायाः रमाभ्यां रमाभ्यः पञ्चमी, रमायाः रमयोः रमाणां षष्ठी, रमायां रमयोः रमासु सप्तमी। हे रमे हे रमाः संबोधनम्। इकारान्ताः स्त्रीलिङ्गशब्दाः। इकारान्तः मति। अत्र अन्तिमवर्णः इ, अतः इकारान्तः इति। इकारान्तः स्त्रीलिङ्गः मति शब्दः। मति मति मतयः प्रथमा, मतिं मति मतीः द्वितीया, मत्या मतिभ्यां मतिभिः तृतीया, मत्यै मतये मतिभ्यां मतिभ्यः चतुर्थी, मत्याः मतेः मतिभ्यां मतिभ्यः पञ्चमी, मत्याः मतेः मत्योः मतीनां षष्ठी, मत्यां मतौ मत्योः मतिषु सप्तमी। हे मते हे मती हे मतयः संबोधनम्। इकारान्तः स्त्रीलिङ्गः कीर्ति शब्दः। कीर्तिः कीर्ति कीर्तयः प्रथमा, कीर्तिं कीर्ति कीर्तिः द्वितीया, कीर्त्या कीर्तिभ्यां कीर्तिभिः तृतीया, कीर्त्यै कीर्तये कीर्तिभ्यां कीर्तिभ्यः चतुर्थी, कीर्त्याः कीर्तेः कीर्तिभ्यां कीर्तिभ्यः पञ्चमी, कीर्त्याः कीर्तेः कीर्त्योः कीर्तीनां षष्ठी, कीर्त्यां कीर्तौ कीर्त्योः कीर्तिषु सप्तमी। हे कीर्ते हे कीर्ति
हे कीर्तयः संबोधनम्। ईकारान्ताः स्त्रीलिङ्गशब्दाः। ईकारान्तः नदी, अत्र अन्तिमवर्णः ई, अतः ईकारान्तः इति। ईकारान्तः स्त्रीलिङ्गः नदी शब्दः। नदी नद्यौ नद्यः प्रथमा, नदीं नद्यौ नदीः द्वितीया, नद्या नदीभ्यां नदीभिः तृतीया, नद्यै नदीभ्यां नदीभ्यः चतुर्थी, नद्याः नदीभ्यां नदीभ्यः पंचमी, नद्याः नद्योः नदीनां षष्ठी, नद्यां नद्योः नदीषु सप्तमी। हे नदी, हे नद्यौ, हे नद्यः संबोधनम्। ईकारान्तः स्त्रीलिङ्गः गौरी शब्दः। गौरी गौर्यौ गौर्यः प्रथमा, गौरीं गौर्यौ गौरीः द्वितीया, गौर्या गौरीभ्यां गौरीभिः तृतीया, गौर्यै गौरीभ्यां गौरीभ्यः चतुर्थी, गौर्याः गौरीभ्यां गौरीभ्यः पंचमी, गौर्याः गौर्योः गौरीणां षष्ठी, गौर्यां गौर्योः गौरीषु सप्तमी। हे गौरी, हे गौर्यौ, हे गौर्यः संबोधनम्। उकारान्ताः स्त्रीलिङ्गशब्दाः। उकारान्तः धेनु, अत्र अन्तिमवर्णः उ, अतः उकारान्तः इति। धेनुः धेनु धेनवः प्रथमा, धेनुं धेनु धेनूः द्वितीया, धेन्वा धेनुभ्यां धेनुभिः तृतीया, धेन्वै धेनवे धेनुभ्यां धेनुभ्यः चतुर्थी, धेन्वाः धेनोः धेनुभ्यां धेनुभ्यः पंचमी, धेन्वाः धेनोः धेन्वोः धेनूनां षष्ठी, धेनौ धेन्वां धेन्वोः धेनुषु सप्तमी। हे धेनो, हे धेनु, हे धेनवः संबोधनम्। ऋकारान्तः मातृ, अत्र अन्तिमवर्णः ऋ, अतः ऋकारान्तः इति। ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः। माता मातरौ मातरः प्रथमा, मातरं मातरौ मातृः द्वितीया, मात्रा मातृभ्यां मातृभिः तृतीया, मात्रे मातृभ्यां मातृभ्यः चतुर्थी, मातुः मातृभ्यां मातृभ्यः पंचमी, मातुः मात्रोः मातॄणां षष्ठी, मातरि मात्रोः मातृषु सप्तमी। हे मातः, हे मातरौ, हे मातरः संबोधनम्। नपुंसकलिङ्गशब्दाः। अकारान्ताः नपुंसकलिङ्गशब्दाः। अकारान्तः फल, अत्र अन्तिमवर्णः अ, अतः अकारान्तः इति। अकारान्तः नपुंसकलिङ्गः फलशब्दः। फलं फले फलानि प्रथमा, फलं फले फलानि द्वितीया, फलेन फलाभ्यां फलैः तृतीया, फलाय फलाभ्यां फलेभ्यः चतुर्थी, फलात् फलाभ्यां फलेभ्यः पंचमी, फलस्य फलयोः फलानां षष्ठी, फले फलयोः फलेषु सप्तमी। हे फल, हे फले, हे फलानि संबोधनम्। अकारान्तः नपुंसकलिङ्गः मित्रशब्दः। मित्रं मित्रे मित्राणि प्रथमा, मित्रं मित्रे मित्राणि द्वितीया, मित्रेण मित्राभ्यां मित्रैः तृतीया, मित्राय मित्राभ्यां
मित्रेभ्यः चतुर्थी, मित्रात् मित्राभ्यां मित्रेभ्यः पञ्चमी, मित्रस्य मित्रयोः मित्राणां षष्ठी, मित्रे मित्रयोः मित्रेषु सप्तमी। हे मित्र, हे मित्रे, हे मित्राणि संबोधनम्।